गतकक्षायां वयं सर्वेपि प्रायः पूर्वतनं श्लोकं किञ्चित् पठितवन्तः इति मन्ये, स्मृतवन्तश्च तस्य अर्थः कः वर्तते इति। अस्याः नाम अत्र शतश्लोकाः सन्ति अस्मिन् काव्ये। प्रत्येकस्यापि दशश्लोकस्य कुलकस्य पद्धतिः इति नाम दत्ता। प्रथमपद्धतिरेव मूर्खपद्धतिः इति। अपण्डितानां मौनमेव विभूषणम् इति कथयति। इत्यत्र ते यथा पण्डिताः वदन्ति तथा ते न वदेयुः सर्वत्रापि इति तत्र भावः। अग्रिमः विचारः नाम श्लोकः किञ्चिदिव दीर्घः अस्ति यद्यपि, तथापि वयं सर्वेपि एकवारं पठितवन्तः इति मन्ये। पुनः पठित्वा अग्रे गच्छामः। अहम् एकवारं पाठयामि, तदुत्तरम् अहमेव एकवारं वदामि, तदा सर्वेपि पुनः मत्साकं स्वस्वस्थानेषु वदन्तु इति प्रार्थना। यदा किञ्चित् ज्ञोहं द्विप इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मि इत्यभवदवलिप्तं मम मनः यदा किञ्चित् बुधजनसकाशादवगतम् तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः। गतकक्षायाम् उक्तमासीत् यत् यदा तदा इति वर्तते इति। वयं जानीमः यदा तथा तदा इति शब्दौ नित्यसम्बन्धिनौ, तथैव यत्र यत्र इत्यपि वर्तते शब्दः, यदि तर्हि इत्यपि वर्तते। यदा हि धर्मस्य ग्लानिर्भवति भारत तदात्मानं सृजाम किमिति, यदा हि धर्मस्य ग्लानिर्भवति अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् इति। तदा तत्र तदा इति भवितव्यमासीत् यद्यपि, तथापि कुतः एकवारमेव वर्तते इत्युक्ते यदा कष्टं भवति तदा अहम् आगमिष्यामि, चिन्ता मास्तु इत्यस्मिन् अर्थे भगवद्गीतायां श्रीकृष्णस्य वचनम्। अतः अत्र यदा एवं किमपि अभूत् तदा अहं तथा आसम्, परन्तु यदा अहम् एवम् अभवम् तदा तत् एवम् अभवत् इत्यस्मिन् अर्थे अत्र विचारद्वयम् उक्तमस्ति कविना भर्तृहरिणा। किमस्ति इति पश्यामः। अत्र केचन शब्दाः सन्ति। शब्दाः नाम अस्माभिः ज्ञातव्याः शब्दाः अद्य विशेषतया। एकः शब्दः अस्ति समभवम्। अत्र अस्मि इति भवेत्, अस्मीति, असमीत्यस्ति, अस्मि इति कुर्वन्तु, तद्वितीयम् अभूत्। तृतीयोऽपि पुनः अस्मि इत्येव शब्दः अत्रापि। अत्र अवग्रहः यस् इति भवति, अत्र यथा अस्ति तथा अत्रापि भवति। अत्र शब्दत्रयं भवति। के विशेषाः एतेषाम् इति किञ्चित् द्रष्टुं प्रयत्नं कुर्मः। ततः अनन्तरं वयं सर्वेपि अग्रे गच्छामः। अत्र किञ्चित् स्क्रीन् दृश्यते वा इदानीम्? अन्यत्? आं महोदय, दृश्यते। वर्ड दृश्यते।
अस्तु वा? इदानीं वयं जानीमः पठति इति शब्दः अस्ति। एकं क्षणं। पठति इति शब्दः अस्ति। अस्य किं भवति? सः पठति, सा पठति इति सर्वेषामपि शब्दानां भवति। एतत् वयं वदामः तथा यथा पूर्वमे उक्तम्, एतत् प्रथमपुरुषे अस्ति। तर्हि किं भवति अत्र प्रथमपुरुषे नाम? यः कोऽपि जनः वर्तते इति चिन्तयामः, सः करोति, तथा अर्थः भवति। मध्यमपुरुषे किं भवति? सर्वदा तत् त्वं पठसि इति भवति। तथैव त्वं युवां पठतः, तथैव यूयं पठथ इति अत्र वाक्यानि भवन्ति। परन्तु पाणिनिः महान् चतुरः आसीत्। केचन भवन्ति अस्माकं लोके सोमारयः। सोमारयः इत्युक्ते कन्नडशब्दः किल, सोमारी इति शब्दस्य इत्युक्ते सोमः नाम चन्द्रः। ज्योतिष्यशास्त्रे ज्योतिष्यशास्त्रे केवलं न, सर्वदापि चन्द्रः अत्यन्तवेगशीलः, सर्वदा शीघ्रतया प्रतिदिनमपि एकं नक्षत्रं क्रमते, एवं बहु शीघ्रं गच्छति। तस्य अरिः अस्ति शनैश्चरः, तस्य नाम एव तथा अस्ति, शनैः शनैः चरति इति शनैश्चरः। तस्य कृते एकस्मात् राशेः द्वितीयं राशिं प्रवेष्टुं तस्य कृते सार्धैकवर्षम् आवश्यकम्। तर्हि एतस्य गति इत्युक्ते 9 दिनानि, अलं 9 दिनानि इत्यपि न, प्रायः सः साक्षात् झटिति गच्छत्येव भवति चन्द्रः सर्वदा। अतः सोमारिः नाम सोमस्य अरिः नाम सदा यः लेजी भवति, तस्य कृते संस्कृतेपि सोमारिः इति वक्तुं शक्यते इति किञ्चिदिव चिन्तनं तावदेव, हास्याय। अतः सः किं करोति पाणिनिः, किमर्थं तत्र त्वं पठसि, युवां पठतः, यूयं पठत इति शब्दानां प्रयोगः कुतः मास्तु इति कृत्वा सः कस्यचित् शब्दस्य उपयोगं करोति। सः अस्ति भवान् अथवा भवति। सः एकं सूत्रं वदति, तत्र तस्य सूत्रं वर्तते भवद्योगे न मध्यमः। भवान् शब्दस्य प्रयोगकरणे, प्रयोगसन्दर्भे मध्यमपुरुषस्य उपयोगः न करणीयः। तर्हि कस्य करणीयः नाम तत्र प्रथमपुरुषस्य उपयोगः करणीयः। इत्युक्ते अर्थः कः इत्युक्ते, यदि भवान् इति शब्दस्य प्रयोगः भवति चेत् भवान् करोति, भवान् वदति, भवान् चलति, भवान् गच्छति, भवान् पठति, भवान् लिखति। तथैव भवती पठति, भवती लिखति, भवती गच्छति, भवती आगच्छति, भवती उपविशति, भवती तिष्ठति, सर्वमपि वक्तुं शक्यते। विशेषो नाम अत्र पुनः त्वम् इति शब्दस्य प्रयोगे किं भवति? त्वं पठसि, त्वं लिखसि, युवां लिखथः, यूयं लिखथ इति कथनं भवति। एतत् वर्तमानकालसूचकाः शब्दाः। वयं तु उत्तमपुरुषं तु जानीमः एव। तत् किं भवति? पठामि। कः पठति? अहं पठामि इत्यत्र आङ्ग्लभाषायां मी इति कथयामः किल, तथैव पठामि, पठावः, तथैव
पठामः इति उत्तमपुरुषस्य प्रयोगाः। वयं प्रतिदिनमपि आदौ श्लोकं वदामः, कक्ष्यायाः आदौ एव। किमिति कक्ष्यायाः आदिः श्लोकेन भवति, तत्र वदामः पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा। कः तत्र पठति इत्यत्र अहं पठामि, अहं वदामि इति सर्वत्रापि उत्तमपुरुषे अस्ति। मया पूर्वमुक्तं, देवः भवतां पुरतः आगत्य स्थित्वा पृच्छति इति चिन्तयामः, भोः गणेशः अत्र परिचितः अस्ति इति कारणेन गणेशस्य पुरतः देवः आगच्छति इति चिन्तयामः। भो गणेश, जगति प्रपञ्चे कः उत्तमपुरुषः इति पृच्छति चेत् देवः आगत्य गणेशः वदति, गणेशेन वक्तव्यं यत् अहम् उत्तमपुरुषः इति। देवः पृच्छति, भोः अहम् उत्तमपुरुषः किल? नैव, भवान् पुरुषोत्तमः यद्यपि भवान् मध्यमपुरुषः, अहं सर्वदा उत्तमपुरुषः एव इति कारणेन पठामि इति वर्तमानकाले भवति। इदानीं संस्कृतभाषायां विशिष्टाः केचन शब्दाः सन्ति। वर्तमानकालः इति वक्तुम् एकः लघु शब्दस्य प्रयोगः कृतः अस्ति, लट् लकारः इति। इदानीं केभ्यश्चित् समस्या पतति, समस्या आपतति, अय्ययो एतत् न जानीमः किल इति। तत्र सूत्रे वर्तते लट् वर्तमाने लेट् वेदे, तथा सूत्रं किमपि दत्तमस्ति। तस्य उररीकरणं मग्गिङ्ग भवति, परन्तु तत् किमिति तद् न जानीमः। परन्तु अत्यन्त सुलभतया किमपि मनसि स्थापनीयं चेत् एवं स्थापयितुं शक्यते। एकवारं कोऽपि वा अन्म्यूट् कृत्वा वक्तुमर्हति। गणेशः वदेत् कः इति। भरत महोदय अस्ति चेत् अन्म्यूट् कृत्वा वदति वा महोदय? अत्यन्तं सुलभमस्ति एतत्। एवं क्रमेण वयं किञ्चिदिव स्मरामश्चेत् बहु सुलभं भवति एतत् सर्वमपि। संस्कृतं तु अत्यन्तं सरलं सुलभमपि अस्ति इति एवमेव ज्ञातुं शक्यते अस्माभिः। सुलभतया एवं स्मर्तुं शक्यते। के सन्ति अत्र? अहमेव वदिष्यामि। उपरिष्टात् ल इत्यस्ति, लि इत्यस्ति। गणेशो वा वदतु, गणेशमहोदय वदतु। ल लि लु लृ ले लो, पुनः ल लि लु लृ। इदानीम् हिंदी भाषायां लेलो इत्यत्र अर्थः स्वीकुर्वन्तु इत्यर्थः। लेलो 5 रुपये का है लेलो, एवं तस्य प्रयोगाः कुर्वन्ति। अत्र वयमपि सुलभतया अवगन्तुम् एतदेवं चिन्तयामः। ला लि लु लृ लेलो इत्यत्र ला लि लु लृ होल् स्क्वेर् लेलो इति तत्र सुलभतया अवगन्तुं शक्यते। एतत् पाणिनिना न उक्तं, परन्तु सुलभमस्ति इति कारणेन चिन्तयितुं शक्यते एवं। किमस्ति अत्र तर्हि? लकारः इत्यत्र प्रथमं ट इति चिन्तनीयम्। सर्वत्रापि ट इति योजनेन किं भवति? लकाराणां नामानि भवति। दृश्यते वा? किमस्ति? एकवारं कोऽपि एकः अथवा एका वा एकवारं म्यूट् कृत्वा कृपया वदन्तु। लट् आम्, लिट् लुट् ऋलट् लेट् लोट् लोट्। पुनः अत्र अस्मिन् भागे लङ् लङ् लिङ् लुङ् लुङ् ऋङ्
अतः सुलभतया यदि स्मर्तव्यं चेत् तत्र किं भवति दशलकाराणां नामानि वदतु इति वदामश्चेत् छात्रेभ्यः ते वदन्ति लट् लोट् लङ् इति सर्वमपि ते कुर्वन्ति परन्तु अस्माभिः यदि वयं सम्यक्तया यदि एतस्य उररीकरणं कुर्मश्चेत् प्रायः सेकेण्ड् द्वयं सेकेण्ड् त्रिष्वेव तत् सुलभतया वक्तुं शक्यते किमिति लट् लिट् लुट् लुट् लेट् लोट् लङ् लिङ् लुङ् लृङ् तावदेव लट् लिट् लुट् लृट् अत्र यत्र कुत्रापि वा भवतु दीर्घः नास्ति लाट् ले लीट् लूट् लृट् इति नास्ति लेलो केवलं विशिष्टौ परन्तु अन्यत् सर्वमपि ट त्यक्त्वा ङ तावदेव वर्तते अतः सुलभतया अवगन्तव्यं चेत् एतत् किं भवति लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ् इति दशलकाराः अत्र कुतः अद्य किमर्थं लकार विचारः स्वीकृतः नाम तत्र अस्ति किल समभवम् इति शब्दः अस्ति अस्मि इत्यपि शब्दः अस्ति अतः ते सर्वेपि शब्दाः भिन्न भिन्न लकारेषु प्रयुक्ताः अतः एव अस्माभिः तेषां किञ्चित् ज्ञानं भवतु इति कारणेन एवम् अद्य लकाराः स्वीकृताः सन्ति अस्ति इति शब्दः अस्ति इति वयं जानीमः अस्ति इति शब्दस्य किं भवति अस्ति स्तः सन्ति इति भवति कस्मिन् पुरुषे प्रथमपुरुषे तथैव असि स्तः इति मध्यमपुरुषे तथैव अस्मि स्वः स्मः इति उत्तमपुरुषे भवति इदानीं चिन्तयामः एतस्मिन् श्लोके अस्मि इति शब्दः मया उक्तं किल अत्र वर्तते पश्यन्तु अस्मि इति अत्र शब्दः प्रयुक्तः अस्ति अस्मि इत्यस्य अत्र परिवर्तनं कर्तुं शक्यते वा एकं क्षणम् अस्मि इत्यत्र अर्थः कः नाम अहम् अस्मि अहमस्मि इत्यत्र अर्थः कः तर्हि अहं सर्वज्ञः अस्मि अहं सर्वज्ञः अस्मि इति अभवत् अवलिप्तं मम मनः इति भवति इति पुनः अत्रापि अस्मि इति अस्ति मूर्खोऽस्मि इति शब्दः अस्ति अतः अहम् अस्मि इत्यस्मिन् अर्थे अत्र तस्य प्रयोगः एवमेव पुनः अन्यः कश्चन शब्दः अस्ति सः शब्दः नाम समभवत् समभवतां समभवं समभवन् एवमेव समभवः समभवतं समभवत पुनः भवति समभवं समभवाव समभवाम एतानि रूपाणि यानि सन्ति एतानि सर्वाणि अपि लङ्लकार रूपाणि तर्हि एतद् लकाराणां विषये भवता उक्तं भवान् उक्तवान् अस्ति परन्तु तेषाम् अर्थं न उक्तवान् किल इत्यत्र किञ्चिदेव अद्य चिन्तयामः लट् इत्युक्ते वर्तमानकालः
वर्तमानः नाम इदानीम् अस्ति इत्यस्मिन् अर्थे वर्तमानकालः अस्ति। तर्हि लङ्लकारः किं भवति इत्यत्र लङ्लकारः भूतकालार्थकः भवति। भूतकालः नाम पूर्वम् इत्यस्मिन् अर्थे इदक्किन्त मुञ्चे इत्यस्मिन् अर्थे वयं सर्वेपि जानीमः। इदानीं किञ्चित् लङ्लकारस्य विषये किञ्चिदिव ज्ञातुं प्रयत्नं कुर्मः। किमर्थम् इत्युक्ते बहूनां छात्राणां कृते लङ्लकारस्तु अत्यन्ततया कठिनं। किमर्थम् इत्युक्ते अत्र किमपि कैच अस्ति, तत्र क्वचित् स्ट्रक् भवितुं तत्र अवकाशः अस्ति। अतः अस्माभिः चिन्तनीयं, किं चिन्तनीयं, पठति इति शब्दस्य प्रयोगे किं भवति, पठ प्लस अ प्लस इ इति भवति, पठ इति भवेत्। एवमस्ति सामान्यतः अस्य रूपं। तथैव पठतः इत्यपि इत्यस्यापि तथैव भवति। परन्तु लङ्लकारे किं भवति, पठति इत्यस्य रूपं भवति अपठत्। किमर्थम् इत्युक्ते अत्र किञ्चिदिव ध्यानं ददतु। तत् एतस्य रूपाणि भवति ति तः अन्ति, सि थः थ, मी वः मः इति रूपाणि वर्तमानकालस्य सामान्यतः। तथैव अस्यापि लङ्लकारस्य किं भवति, त ताम् अन्, अह तं त, अम् आव आम इति रूपाणि भवन्ति। तर्हि तद् पठत् भवति किल इति प्रश्नः उद्भवति। तद् पठत् पठतां पठन् इति भवति किल इत्युक्ते नैव। किमर्थम्, अत्र पठ इति यदस्ति किल, तस्य पुरतः तस्मात् पूर्वम् अस्माभिः ज्ञातव्यं तद् लङ्लकारे चेत् अकारः प्रथमं भवति। अकारः कुत्र भवति, अयं धातुः धातोः पूर्वं भवति। एवम् एतत् लङ्लकारस्य रूपम्। बहूनां छात्राणां यथा अहं जानामि, सर्वेषामपि एतस्य अकारस्य विस्मरणं भवति। प्रथमम् अकारं स्थापनीयम् इति बहवः न जानन्ति, न स्मरन्ति च। अतः तेषां कृते किं भवति, लङ्लकारमित्युक्ते अत्यन्तं कष्टम्। सर्वदा जानीमः, अकारः कुत्र भवति नाम धातोः पूर्वम्, इमीडियेट्लि बिफोर् दि धातु। तर्हि तत्र समभवम् इत्यस्ति, तत्र रूपं कथं भवति, समभवम् इति अत्र अस्ति, परन्तु अकारेण आरम्भः किल, असमभवम् इति भवेत् किल इत्युक्ते नैव। किमर्थम्, अत्र अम् इति उपसर्गः। उपसर्गः कः इत्यत्र, उपसर्गो नाम किमपि प्रीफिक्स् इति चिन्तयामः, किमपि स्थापयामः पूर्वम् इति। तद् कदाचित् अग्रे वदिष्यामि। तत्पुरतः अकारः भवति, तदनन्तरं उ इति शब्दः अस्ति। भव इति लिखामि अस्माकम् अभ्यासाय, प्लस् अ प्लस् त। अत्र किं भवति, तद्रूपं स म भ व त। सत्यं वा, समभवत् इति अत्र शब्दः अस्ति किल, अवगतं किल। किमर्थम्, अत्र अकारः योजनीयः इति बहूनां मनसि न भवति, ते विस्मरन्ति इति कारणेन बहु कष्टम् अनुभवन्ति। तस्य प्रयोगे, लङ्लकारस्य प्रयोगे। तर्हि अकारः कुत्र भवेत्, अकारः धातोः पूर्वम्, इमीडियेट्लि बिफोर् दि धातु। यदि उपसर्गः भवति चेत् प्रथमम् उपसर्गः, तदनन्तरम् अकारः, तदनन्तरं धातुः। प्रथमम् उपसर्गः,
तदनन्तरम् अकारः तदनन्तरं धातुः इति अस्माकं चित्ते भवतु। एवम् अत्र पुनः श्लोकं प्रति आगच्छामः। यदि अत्र कोऽपि संशयः अस्ति चेत् कृपया वदन्तु। अहम् इदानीं श्लोकं प्रविशामि। एतस्मिन् विषये कोऽपि सन्देहः अस्ति वा कस्यापि वा? लट्लकारस्य वदतु भगिनि। परन्तु अपठत् आ प्लस् पट प्लस् आ प्लस् धातु ति इति तत्र रूपाणि भवन्ति। त इति तत्र रूपाणि, लङ्लकारस्य रूपाणि एवं भवति। त ताम् अन् इति भवति। अत्र अस्ति ति तः अन्ति इति भवति कस्मिन् लट्लकारे। अस्तु वा? इदानीं किञ्चित् पश्यतु। ति अः अन्ति एतत् कस्य रूपाणि? लट्लकारस्य रूपाणि। गच्छति गच्छतः गच्छन्ति, पठति पठतः पठन्ति, वदति वदतः वदन्ति अभवत्। अस्तु वा? परन्तु लङ्लकारे किं भवति? तु ताम् अन् इति भवति इत्यत्र इदानीम् अ योजयित्वा वदतु। अपठत् अपठताम् अपठन्। अस्तु वा? लिख धातुः वदतु। लिख धातुं योजयित्वा वदतु। अलिखत् अलिखत् अलिखताम् अलिखन्। सम्यक्। इत्युक्ते अत्र पूर्वं किं भवति? सः अलिखत्। कः? गणेशः अलिखत्, गोविन्दः अलिखत्, कालिदासः अलिखत्। अस्तु अस्तु ज्ञातम्? अस्तु धन्यवादः। अस्तु अन्यस्य कस्यचित् छात्रस्य अथवा संस्कृताभिमानिनः प्रश्नः अस्ति चेत् कृपया प्रष्टुं, संशयः अस्ति चेत् प्रष्टुमर्हन्ति। नास्ति कस्यापि इति मन्ये। अस्तु वा? अतः अयं शब्दः समभवम् इति शब्दः यः अस्ति सः अत्र दृश्यते किल इदानीं? समभवम् इति अत्र क्रियापदमस्ति। तस्मिन् विषये अस्माकं चित्तम् एतावत्पर्यन्तम् आसीत्। इदानीं कवेः विचारं किमपि चिन्तयितुं प्रयत्नं कुर्मः। यदा किञ्चित् ज्ञः अहमिति अत्र शब्दः अस्ति, अतः समभवम् इति शब्दः सङ्गच्छते, तत्साकं भवति। यदि कन्नडभाषायां यः कोऽपि वा होगुत्तेने इति वदति चेत् यारु इति न पृच्छामः। होग्तिनि इत्युक्ते यार् होग्तिनि इति न पृच्छामः। अस्तु वा? अतः अग्रे चिन्तयामश्चेत् नीनु होग्तिया इत्यत्र होग्तिया इत्युक्ते अवनु होग्तिया न अल्ल, नीनु होग्तिया इत्येव तत्र प्रश्नः। होक्ताने होक्ताळे इति वदामश्चेत् यारु इति प्रश्नः भवति। अतः यदा वयम् उत्तमपुरुषस्य प्रयोगं कुर्मः तदा अवश्यकतया अहम् इति शब्दस्य प्रयोगः करणीयः इति नास्ति। अगच्छम् इत्युक्ते अर्थः कः? अहम् अगच्छम्, अहं गतवान्। अपठम् इत्युक्ते अर्थः कः? अहं पठितवान् इत्येव अर्थः। तत्र अपठत् इत्युक्ते प्रश्नः भवति कः? का उषा भगिनी अपठत्, पर्वतभगिनी अलिखत्, पर्वतवर्धिनी भगिनी अलिखत्, गौरी भगिनी अवदत्। तथा तत्सर्वमपि कः अथवा का इति वक्तव्यं भवति। परन्तु मध्यमपुरुषे उत्तमपुरुषे क्रियापदस्य प्रयोगेणैव कः पुरुषः इति ज्ञायते इति कारणेन अवश्यकतया तस्य त्वं युष्मत् शब्दस्य अहम् अस्मत् शब्दस्य प्रयोगः करणीयः इति नास्ति। अत्र ज्ञः इत्यत्र किञ्चित् ज्ञातवान् इत्यर्थः। यदा अहं किञ्चित् ज्ञातवान्, अहं किञ्चित् वा ज्ञातवान् एव, तदा अहं किम् अभवम्? द्विपः इव मदान्धः समभवम्। द्विपो नाम
द्वाभ्यां पिबति इति द्विपः नाम गजः। गजः कथं जलं पिबति? वयं कथं जलं पिबामः? हस्ते चषकः भवति, चषके पानीयं भवति, तद् एवमेव मुखे स्थापयामः। वयं साक्षात् मुखेन एव स्थापनं भवति अस्माकं पानं नाम। परन्तु गजः कथं पिबति? सः स्वस्य शुण्डः भवति किल, तेन द्वारेण जलं सर्वमपि सः आकर्षति। यदि छात्राः अस्माकं गृहेषु शाविगे इति कुर्मः, तस्य स्वीकरणसन्दर्भे तस्य एकं भागं स्वीकृत्य इति चूषन्ति, तदा कुर्वन्ति चेत् साक्षात् अन्तः प्रविशति इति तेषां महान् आनन्दः। नूडल्स् न खादनीयं, परन्तु आवश्यकतया एतस्य शाविगे तस्य खादनं युक्तं। केषाञ्चन गृहेषु न खादन्ति, यतोहि तत् नागसम्बन्धी वर्तते इति कारणेन तत् त्यजामः सामान्यतः। कुतः अस्य प्रयोगः अत्र नाम, तत् शुण्डेन गजः, सः गजः शुण्डेन पूर्णतया जलं सर्वमपि आकृष्य सञ्चूष्य मुखे स्थापयति। मुखे नाम तत्र तेषां बायि वदनं वदने स्थापयति। अतः सः द्वाभ्यां पिबति इति द्विपः इति कथितः भवति। सः द्वाभ्यां पिबति, द्वयेन पिबति, द्वयोः पिबति। केन? तेन शुण्डेन तथा मुखेन इति कारणेन संस्कृतभाषायां बायि इति वक्तुं मुखम् इत्येव शब्दः। तत्र यदा अहं किञ्चिदिव ज्ञातवान् तदा अहं किम् अभवम्? मदान्धः इव समभवम्। अहं मदेन अन्धः समभवम्। अहं सर्वं जानामि। किं वा तत्र? अहं सर्वं जानामि, गूगल् मीट् सर्वमपि अहं जानामि एव। किमर्थम्? अहम् एकदा अत्र आयोजनं कुर्वन्नस्मि इति कारणेन। किञ्चिदिव ज्ञातं मया। एतस्मात् पूर्वं, कोरोना पूर्वं, कोविड् पूर्वं न कस्यापि चित्ते आसीत् एवमपि आन्लैन् कर्तुं शक्यते पाठान् इति। परन्तु तदनन्तरं ज़ूम् आगतम्। ज़ूम् आगमनानन्तरं किमभूत्? ओहो, एवमपि आन्लैन् प्लाट्फार्म् सन्ति इति कैश्चित् ज्ञातम्। अहमपि ज्ञातवान् तथैव। ज्ञात्वा अस्माकं विद्यालये एका गोष्ठी आसीत्। अहम् उक्तवान्, ज़ूम् बहळ सुलभः इदे रे, ज़ूम् बहु सुलभमस्ति, चिन्ता नास्ति, तत्र एतत् सर्वं कर्तुं शक्यते इति। किञ्चिदिव ज्ञातं किल, मदान्धः इव। यदा गजस्य मदः अधिकः जायते, सः अनियन्त्रितः गच्छति। तस्य नियन्त्रणं स्वयमेव कर्तुं न शक्नोति। यदा अहं किञ्चिदिव ज्ञातवान् तदा अहं किमभवम्? अहं मदेन अन्धः अभवम्। केन इत्युक्ते कथमिव इत्युक्ते द्विपः इव। इव इत्युक्ते यथा आङ्ग्लभाषायां लैक् इति वदामः किल, तद्वत् इति अर्थः। यदा अहं किञ्चित् ज्ञातवान् तदा अहं चिन्तितवान्, अहं सर्वमपि जानामि, अहमेव अत्र सर्वज्ञः इति मम मनसि आगतं। तदा किमभूत्? तदा किमभवत्? कविः अग्रे वदति, तदा सर्वज्ञः अस्मि, अहं सर्वं ज्ञातवान् अस्मि। कदा? यदा किञ्चित्, यदा अल्पज्ञः अभवम्, अल्पमेव ज्ञातवान्, तदा अहं सर्वज्ञः अस्मि इति मम मनः अवलिप्तम् अभवत्। अवलिप्तम् इति अभवत् इति शब्दः अत्र दृश्यते, वयं द्रष्टुं शक्नुमः। अत्र इति शब्दः भवति, इति अनन्तरम् अकारः भवति, तदनन्तरम् अभवत् इति भवति, अभवदनन्तरम् अकारः अस्ति, अतः अभवदवलिप्तम् इति भवति। अवलिप्तं नाम मम मनः गर्वेण पूरितम् अभूत्, गर्वेण पूरितम् अभवत्। किमर्थम्? अहं सर्वं जानामि, अहं सर्वज्ञः इति। सर्वं ज्ञातवान् वा इत्युक्ते नैव, अहं किञ्चित् ज्ञातवान्। यदा किञ्चित् ज्ञात्वा मदान्धः इव, मदयुतगजः इव अहं किं कृतवान्? अहं सर्वज्ञोऽस्मि इति विचिन्तितवान्। तदा मम मनः पूर्णतया गर्वेण आविष्टमासीत्। मनः
नपुंसकलिङ्गान्त शब्दः पूर्णतया अभवत् मम मनः। परन्तु एकदा अहं केनचित् साफ्ट्वेर् इंजीनियर् अथवा यः साफ्ट्वेर् सम्यक्तया जानाति तेन साकं वार्तालापकरणसन्दर्भे तदा मया ज्ञातं ज़ूम् एका एव नास्ति इति। तर्हि किमस्ति? वेबेक्स् अस्ति, तदनन्तरम् एतत् गूगल् मीट् अस्ति, तथैव अन्यदपि मीट् वेदिकाः सन्ति। इदमिदानीं नूतनतया अस्ति जियो मीट् इत्यपि। ओहो, तथा वा? अय्यय्यो, अहम् अन्यत् किमपि चिन्तितवान् किल इति विचिन्त्य यदा किञ्चित् अधिकमपि न तत्र किञ्चित् बुधजनसकाशात् अवगतं, बुधजनैः साकं यदा अहं तैः साकं वार्तालापं कुर्वन्नासं, यदा तैः साकं वार्तालापं करोमि स्म, तदा मया ज्ञातं केवलं ज़ूम् न, तत्साकं गूगल् मीट् इत्यपि अस्ति, तत्र शेर् कर्तुमपि शक्नुमः वयं। तदा एवं रूपेण फैल् द्वयमपि सकृदेव स्थापितुं शक्यते इति मया ज्ञातं। तदा मम मनसि किमभवत्? तदा अहं मूर्खः अस्मि। अय्यय्यो, अहमेतद् न ज्ञातवान् एव आसं किल, अहमेतदपि न ज्ञातवान् एव। ओ, एतावदस्ति वा एतस्मिन्? अहं चिन्तितवान् एतदेव केवलमस्ति इति। नैव, लोकः महान् अस्ति। लोकः इतोपि ज्ञानं दातुं शक्नोति, अर्हति। लोकः नाम केवलं मम मनः न इति कारणेन अहं मूर्खः अस्मि इति मे मदः व्यपगतः। इत्युक्ते ज्वरः न्यूनः भवति, तदा मयि, मम शरीरे, मम मनसि यः मदः आसीत् तद् तथैव अपगतः, तद् न्यूनः अभूत्। यदा किञ्चित् ज्ञातवान् आसं तदा अहं सर्वज्ञः अस्मि इति मम मनसि आसीत्। परन्तु यदा ज्येष्ठैः साकं, शिष्टैः साकं, सुसंस्कृतैः साकं, संस्कारी जनैः साकं, तथैव विद्वज्जनैः सह तथा एतैः साकं यदा अहं वार्तालापं कृतवान् तदा मम मनसि आगतः विचारः नाम, अरे, अहं सर्वं न जानामि, अहं केवलं किञ्चित् जानामि इत्यत्र अहं तावदपि न जानामि इति कारणेन ओहो, अहं मूर्खः एव अस्मि इति यदा अहं ज्ञातवान्, मम शरीरे, मम मनसि मदः आसीत् किल, अहं सर्वं जानामि इति मदः आसीत् किल, तत् ज्वरः इव न्यूनः अभवत्। मदः एव न्यूनः भूत्वा अहं सामान्यजनः अभवम्। सामान्यजनस्य लक्षणं किं? सः सर्वदापि पण्डितेभ्यः नमति, ज्येष्ठेभ्यः सः सर्वदा नमस्कारं करोति, सर्वदा स्वस्य अपेक्षया अन्येषां ज्येष्ठानां कृते सर्वदा गौरवं प्रकटयति। सः सर्वदापि लघुबालकः एव अस्ति इति कारणेन इति विचिन्त्य तैः सर्वमपि जानाति, ज्ञातुं प्रयत्नं करोति। एवं क्रमेण यदा अस्मासु नाम अस्माकं शरीरे, अस्माकं मनसि, यदा अस्माकं मनसि सुष्ठु ज्ञानमस्ति चेत् न कदापि अस्माकं गर्वः। सर्वदा किं भवति? सः एव ज्येष्ठः, सः एव श्रेष्ठः। अतः पूर्वमुक्तं किल तद् लौकिकगाथा, he who knows not and knows not, he knows not, he is a fool, shun him. He who knows not and knows he knows not, he is innocent, teach him. He who knows and knows not, he knows. सः कः? He is asleep. सः निद्रालुः, सः निद्रां कुर्वन् अस्ति।
सः शयानः अस्ति wake him he who knows and knows he is wise follow him इति अतः अस्माकं देशे पण्डितेभ्यः विदुषजनेभ्यः अत्यन्तं गौरवमस्ति अद्यापि वयमपि तदेव पालनं कुर्मः वयं द्विप इव मदान्धाः न भवेम परन्तु बुधजनसाकं सर्वदा अस्माकं चलनं चिन्तनं तैः साकं साङ्गत्यं भवतु इति कथयित्वा अग्रिमं श्लोकं गच्छामः इति चिन्तयामि यदि अत्र कोऽपि सन्देहः अस्ति चेत् कृपया प्रष्टुमर्हन्ति अन्म्यूट् कृत्वा पृच्छन्तु यस्य कस्यापि वा सन्देहः अस्ति वा अहं किञ्चित् मन्दं गच्छन् अस्मि समयः अतीतः इति कारणेन अग्रिमं श्लोकं पठित्वा गन्तुं शक्यते स्म अस्तु चिन्ता नास्ति कस्यापि सन्देहः अस्ति वा तदहं चिन्ता मास्तु अहं प्रेषितवान् आसं तद् आगतम् अस्तु चिन्ता मास्तु अहं पाठयिष्यामि मम परितः एव आं महोदय हा दृश्यते किल आं दृश्यते अस्तु वा इदानीम् इदं श्लोकः अयं श्लोकः किञ्चित् वा हा किञ्चित् पठामः पठित्वा विरमामः यदि कोऽपि सन्देहः अस्ति चेत् कृपया अन्म्यूट् कृत्वा पृष्टुं शक्नुवन्ति श्लोकस्य पाठनानन्तरं कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं कृमिकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं निरुपमरसं प्रीत्या खादन्नरास्थि निरामिषम् निरुपमरसं प्रीत्या खादन्नरास्थि निरामिषम् सुरपितरमपि श्वा तत्र रकारः योजनीयः सुरपितरमपि श्वा पार्श्वस्थं विलोक्य न शङ्कते सुरपिता न सुरपतिः तत् सुरपतिमपि श्वा पार्श्वस्थं विलोक्य न शङ्कते सुरपतिम् अपि श्वा पार्श्वस्थं विलोक्य न शङ्कते न हि गणयति क्षुद्रो जन्तुः परिग्रहफल्गुताम् न हि गणयति क्षुद्रो जन्तुः परिग्रहफल्गुताम् इति आगामिकक्ष्यायाः श्लोकः इदानीम् अस्य पदान्धस्य विचारस्य श्लोकस्य विषये यस्य कस्यापि वा सन्देहः चेत् कृपया प्रष्टुमर्हन्ति नो चेत् वयम् ऐक्यमत्र वदामः